హరి ఓం శ్రీ మహాగణాధిపతయ్యే నమ శివ్యో నమ గంగణపతయే నమ మంగళాష్టంగా నేర్చుకుందాం ఇంకా సుముహూర్తం దిగడా చూడనిక చెప్పి మంగళాష్టంగా చేద్దాం సుముహూర్తం చేస్తాం హరి ఓం మంగళాష్ట గురు ఓం హరి ఓం లక్ష్మి पुनत्रये निवसतो देवान् मनुष्योर्गान् संस्थातुः कर्णानिधेः कर्णया मार्ताण्डवंशेयु कौसल्या निजगर्भसम्भवतु ते जन्मन्यसाधारणे जातश्री प्रभुनायकस्य जननं कुर्यात्सदा मङ्गलं शुभलग्नसावधाना सुमुहूर्त सावधाना श्रीलक्ष्मीनारायण सावधाना वारजा दलस्यामो रतिं कोमलं पार्वत्या च महेश्वरेण सिरसा सज्जन्धितं सर्वदा निश्चापान्वय गौतमस्य वनिता शीला सीता सीताराघवयो विवासमये दया सदा मङ्गलं शुभलग्नसावधाना सुंहोर्तसावधाना श्रीलक्ष्मीनारायणचिन्तन सावधाना ं वैदेहि वधुराभिलाषण विदःकावसमापुति विख्यातं भुवनत्रयं हरधर्भङ्गीकृतं लीलया विश्वामित्रपराशराजमुरिभिः तत्सन्निधानान्वितं सीता राघवयो युवासमये देया सदा मङ्गलं सुबलक्षसावधाना सुमुहूर्तसावधाना श्रीलक्ष्मीनारायण सावधाना श्रीरामं जनकात्मज रघुवरं प्रत्यग्मुखं प्रामुखीं दोर्भ्यामञ्जेनाञ्जनेन वनिता मा पूर्वमुक्ताफलैः नानारक्तविराजमानकलशं पारीयतं सागरं सीता राघवयो निवासमये दया सदा मङ्गलं शुभरग्नसावधाना सुमहोक्तसावधाना श्रीलक्ष्मीनारायण सावधाना, सावधाना। कल्याणं कवीयकोमलकरै रात्राक्षतारोपणं पुरसरं कविगुरो विप्रा शिशानुग्रहं बाह्योः कङ्कणबन्धनं दशगुणं माङ्गल्यसूत्रान्वितं सीताराघवयो विवाहसमये दया सदा मङ्गलम् शुभलग्नसावधाना सुमहोर्तसावधाना श्रीलक्ष्मीनारायणचिन्तनसावधाना श्रीरामश्वासीतया कृतवहे वैवाहिके साक्षिके कृत्वा स्याद्विपञ्चके कृतकरं गृहं सकोणेभृतं राजा ओम प्रत्ययं सीता राघवयो विवाहसमये तया सदा मङ्गलं सुबलग्नसावधाना सुमहूर्त सावधाना श्रीलक्ष्मीनारायण सु सावधाना, सावधाना वस्त्रावन्धनमोक्षणौ वधुवरक्का सत्पतिरोहणौ पूर्वकुम्भे पूर्वकुम्भभिषेकवध्वोपासनानन्तरम् पूर्वकुंभभिषेक होम विधपासनांदर बुद्धाशीर्वचन समस्तफलद्वशिसंदर्शन सीता राघवो युवासम जया सदा मंगल शुभलग्न सवधान शुमुहूर्त सवधलारायण सवधार दाशरथे प्रणम्य स्रसा सलज्जया लोकितम् अन्योन्यं नान्दयो रघुवते तद्भूतमन्दस्फतं सौगत्यं महतीम् अयोध्यानगरीं सिंहासनारूढितम् राघवयो निवासवये यया सदा मङ्गलं सुभलग्नसावधान सुम्होत्तसावधान श्रीलक्ष्मीनारायण चिन्तनसावधाना निश्चेयद्वरमङ्गलाश्चकमिदं लोकोपकारप्रदं पुण्यं मङ्गलदायकं शुभकरं सौभाग्यदं सम्पदं ये कुर्वन्ति पठन्ति शुभरदिने एषया सन्ततं सीताराघवयो निवासमये यया सदा मङ्गलं शुभदग्नसावधाना सुहोत्तसावधाना श्रीलक्ष्मीनारायणचिन्तनसावधाना